हरि ओम श्री संकटनाशक गणेशाय स्तोत्रम्। ओम प्रणम्य शिरसा देवं गौरीपुत्र विनायकं भक्तवासा स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादश गणपतिं द्वादशं तुं गजाननं द्वादशैतानि नामानि त्रैसन्ध्यं य पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिश्च जायते। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेता गणपतिस्त्रोतं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशया। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पये तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादता। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा।